महाभारतं दक्षिणसमुद्रस्य समीपं सौभद्रः नाम कश्चन तटाकः अस्ति। अर्जुनः यदा तत्र स्नानार्थं गतवान् तदा तत्रीयाः ब्राह्मणाः तं निरुध्य उक्तवन्तः, एतेन सौभद्रेण तटाकेन सह पालोमः, कराण्डवः, प्रसन्नः, भारद्वाजः इति तटाकाः सन्ति। एतेषु 5 तटाकेषु गतेषु वर्षेषु कोऽपि स्नानं न कृतवान्। नाममात्रेण ते तटाकाः सन्ति। तेषु मकराः सन्ति, अतः तेषु पादस्थापनम् अपायकरम् इति। एतं विषयं जानन्नपि अर्जुनः मकरेभ्यः भीतः सन् यदि स्नानं न करोमि तर्हि तत्पुरुषलक्षणं न। एतावत्पर्यन्तम् एकमपि तीर्थम् अविहाय सेवमानः अस्मि, अतः अत्र स्नानं करोमि एव इति चिन्तयन् तटाके अवतीर्णवान्। जलस्य कम्पनकारणतः तटाके विद्यमानः कश्चन मकरः वेगेन आगत्य अर्जुनस्य पादं गृहीतवान्। तदा अर्जुनः तं तटपर्यन्तम् आकृष्य आनीतवान्। तत्क्षणमेव तस्य मकरस्य रूपम् अदृश्यं जातम्। सः मकरः स्त्रीरूपं प्राप्तवान्। तस्य परिवर्तनं दृष्ट्वा तत्र्याः ब्राह्मणाः अर्जुनः च दिग्भ्रान्तः अभवन्। अनन्तरम् अर्जुनः आश्चर्येण तां पृष्टवान्, भवती का? केन कारणेन भवती एतत् रूपं धृत्वा तटाके अस्ति? कथं भवत्याः रूपपरिवर्तनं जातम् इति। तदा सा उक्तवती, अहं काचित् अप्सराः, मम नाम वर्गा। शापस्य कारणतः सौरभेयी, समीचिः, पसा, लता चेति मम 4 सख्यः अहम् इव मकररूपं धृतवत्यः। ताः अपि समीपस्थेषु तीरेषु सन्ति। यथा भवतः मम शापविमोचनम् अभवत् तथा तासाम् अपि भवतु इति। आर्ये, आश्चर्यकरम् अस्ति भवतीनां कथा। एतादृशभयङ्करः शापः भवभीतिः कथं प्राप्तः इति अर्जुनः तां पृष्टवान्। तदा वर्गा आत्मनः कथाम् उक्तवती। वयं 5 जनाः अपि दिक्पालकानां नगरं पश्यन्त्यः भूलोकम् आगच्छन्त्यः आस्म। तदा कस्मिंश्चित् वने वयं तपः कुर्वन्तः कश्चित् ब्राह्मणः दृष्टवत्यः। सः तेजोमयः सुन्दरः च आसीत्। तस्य तपोभङ्गः करणीयः इति दुर्भावना अस्मासु उत्पन्ना। तस्य पुरतः वयम् उद्रेककरं वचनम् उक्तवत्यः, विविधानि नृत्यानि कृतवत्यः, परन्तु सः विलोचितः न जातः। तृणवत् अस्मान् दृष्टवान्। ते अस्माकं कारणेन तस्य क्रोधः आगतः। अतः सः शापं दत्तवान् यत् भवत्यः मकराः भवन्तु इति। अनुक्षणमेव वयं तस्य पादौ गृहीत्वा शापस्य अपेक्षया मरणमेव वरं, कृपया दयां प्रदर्शयतु इति प्रार्थितवत्यः। 100 वर्षपर्यन्तं भवतीभिः मकरजीवनं करणीयम् एव। अनन्तरं कोऽपि भवतीः गृहीत्वा तटम् आनेष्यति चेत् शापविमोचनं भविष्यति इति सः ब्राह्मणः उक्तवान्। तदा आरभ्य वयं मकराः स्मः। अतः अहं भवन्तः निवेदयामि यत् भवान् अवशिष्टेषु 4 तटाकेषु विद्यमानाः मम सखीः अपि तटम् आनयतु, तटाकान् पवित्रीकरोतु इति। तस्याः प्रार्थनानुसारं 4 तटाकेषु अवतीर्य अर्जुनः तत्र्याणाम् अप्सरासां शापविमोचनं कृतवान्। तदनन्तरं तेषां 5 तटाकानां नाम नारीतटाकाः इति परिवर्तम् अभवत्। अर्जुनः ततमणिपुरं प्रत्यागत्य चित्राङ्गदया सह गार्हस्थ्यजीवनम् आरब्धवान्। अनन्तकाले चित्राङ्गदायाः बभ्रुवाहनः नाम पुत्रः जातः।
वंशोद्धारकः भवतु भवान् इति पुत्रम् आशिषा अनुगृह्य तं पितुः समीपं प्रेषितवती चित्राङ्गदा। अर्जुनः ततः समीपे विद्यमानं प्रभासतटाकं गत्वा स्नानं कृत्वा तत्रैव वटवृक्षस्य अधः शयनं कृतवान्। तत्र अर्जुनस्य गदनामकस्य यावदस्य परिचयः अभवत्। सः कृष्णस्य अर्जुनायाः सुभद्रायाः सौन्दर्यविषयम् अर्जुनं विस्तारेण उक्तवान्। अर्जुनः अपि श्रुतवान् आसीत् यत् सुभद्रा मेनकायाः अपेक्षया अपि अधिकसौन्दर्यवती इति। सुभद्रादृष्ट्या तस्याः प्रीतिः सम्पादनीया इति अर्जुनः चिन्तितवान्। प्रभासतटाकतः अनतिदूरे द्वारका अस्ति। तत्र कृष्णः वसति स्म। सन्न्यासिनां विषये यादवानां महती भक्तिः। अतः अर्जुनः निर्णीतवान् यत् सन्न्यासिवेषं धृत्वा द्वारकां प्रति गन्तव्यम् इति। तावती काले अर्जुनः तीर्थयात्रां कुर्वन् प्रभासतटाकम् आगतवान् अस्ति इति वार्तां गुप्तचराणां द्वारा कृष्णः ज्ञातवान् आसीत्। सः अर्जुनस्य समीपम् आगत्य किमिदम् अर्जुन, कः एषः वेषः भवतः? किमर्थं भवान् वेषं परिवर्तितवान् इति पृष्टवान्। तदा अर्जुनः आत्मनः मनोभिलाषां कृष्णं सूचितवान्। कृष्णः अर्जुनस्य प्रस्तावम् अङ्गीकृत्य भवान् रैवताद्रेः समीपे भवतु इति उक्त्वा तम् आत्मना सह नीतवान्। तत्र सुखभोजनेन नृत्यगायनेन च द्वौ अपि सन्तोषेण कालं यापितवन्तौ। अनन्तरदिने प्रातः अर्जुनस्य वासादिनिमित्तं सर्वविधव्यवस्थां कृत्वा कृष्णः द्वारकां गतवान्। अनन्तरं केषुचित् दिनेषु एव रैवताद्रेः उपरि महान् उत्सवः सञ्जातः। तम् उत्सवं द्रष्टुं द्वारकातः वासुदेवः, उग्रसेनः, अक्रूरः, बलरामः, कृष्णः, प्रद्युम्नः इत्यादयः यादवाः, देवकी, रेवती, रुक्मिणी, सत्यभामा, जाम्बवती इत्यादयः स्त्रियः, सुभद्रा इत्यादयः कन्याः च आगताः। तेषां मध्ये विद्यमानानां सुभद्रां दृष्ट्वा अर्जुनः सन्तुष्टः। उत्सवं समाप्य सर्वेऽपि द्वारकां गतवन्तः। कृष्णस्य वचनानुसारम् अर्जुनः रैवताद्रिं त्यक्त्वा द्वारकायाः पार्श्वे विद्यमानं वृन्दावनं गतवान्। तत्र आगताः बलरामादयः यादवाः अर्जुनं दृष्ट्वा तस्य कपटसन्न्यासित्वा अज्ञात्वा तं नमस्कृतवन्तः। भवान् किं किं पुण्यस्थलं दृष्टवान्? अत्र भवान् कति दिनानि स्थापयति इति पृष्टवन्तः ते। अर्जुनः तान् उक्तवान्, 4 मासान् यावत् अत्रैव स्थास्यामि। तन्नाम आषाढशुक्लपक्षतः कार्तिकशुक्लपक्षपर्यन्तम् अत्रैव मम वासः इति। एतत् वचनं श्रुत्वा बलरामस्य महान् सन्तोषः जातः। सः कृष्णं पृष्टवान्, एतस्मै सन्न्यासिने सुभद्रायाः अन्तःपुरस्य पार्श्वे लतागृहे एव कुत्रचित् कुटीरं निर्माय दद्मः। एतत् अनुमतं खलु भवतः इति। एषः सन्न्यासी सुन्दरः अस्ति, सुभद्रा अपि सुन्दरी अस्ति। अग्रे किमपि भविष्यति चेत् का गतिः इति भयं मम इति कृष्णः संशयः प्रकटितवान्। तथा सर्वान् संशयदृष्ट्या मा पश्यतु, एतत् उचितं न, परन्तु तस्मै कुटीरं मास्तु। सुभद्रायाः अन्तःपुरे विद्यमानम् एकं मन्दिरं दद्मः इति बलरामः उक्तवान्। कृष्णः अग्रजस्य वचनं तिरस्कर्तुम् अशक्नुवन् इव व्यवहृतवान्। अनन्तरम् अर्जुनं सुभद्रायाः अन्तःपुरं सम्प्रेष्य सः रहसि रुक्मिणीं सत्यभामां च
वास्तविकं विषयम् आद्यन्तं निवेदितवान्। एतदनन्तरं सः सुभद्राम् उक्तवान्, सहोदरी, सन्यासी भवत्याः अन्तःपुरे अस्ति। भवती भवत्याः सख्यः च तस्य वचनानुसारं सर्वां व्यवस्थां कुर्युः। तस्य स्नानभोजनादिकविषये अजागरूकता मास्तु। सन्यासिनः सेवां कृत्वा बह्व्यः कन्याः सत्फलं प्राप्तवत्यः सन्ति इति। कृष्णस्य आदेशं पालयन्ती सुभद्रा अर्जुनस्य किञ्चिदपि कष्टं यथा न भवेत् तथा सेवां कुर्वती आसीत्। सुभद्रायाः सौन्दर्यं दृष्टवतः अर्जुनस्य परमानन्दः जातः। तस्य तीर्थयात्रायाः समयः अतीतः, परन्तु इन्द्रप्रस्थं प्रति गमनविषये चिन्तनमेव न आसीत् तस्य। अर्जुनस्य यादृशी स्थितिः आसीत् तादृशी एव स्थितिः आसीत् सुभद्रायाः। सा सदा अर्जुनमेव ध्यायति स्म। अर्जुनस्य विषये यथा तस्याः उत्तमा भावना भवेत् तथा व्यवस्थां कृतवान् आसीत् गदः। कृष्णः अपि जनानां पुरतः अर्जुनं बहुधा प्रशंसति स्म। अर्जुनः इव भवान् धनुर्विद्यापारङ्गतः भवतु इति यादवाः स्वपुत्राणाम् आशीर्वादं कुर्वन्ति स्म। एतत् सर्वं सुभद्रा अपि शृणोति स्म। एतादृशानां शृण्वतः अर्जुनविषयकः तस्याः अनुरागः दिने दिने वर्धते स्म। यदि यः कोऽपि इन्द्रप्रस्थः आगच्छति तर्हि तम् अर्जुनस्य विचारं बहुधा पृच्छति स्म सा। अर्जुनस्य विविधाः लीलाः श्रुत्वा महान्तम् आनन्दम् अनुभवति स्म च। एकदा अर्जुनः एकाकी यदा आसीत् तदा तस्य सेवां समाप्य सुभद्रा पृष्टवती, भवान् कति देशान् दृष्टवान्? भवान् इन्द्रप्रस्थं जानाति वा? मम मातुलानी कुन्तीदेवी कुशलिनी किम्? धर्मराजादयः कथं सन्ति? विशालनेत्रं दीर्घबाहुम् अर्जुनं दृष्टवान् वा भवान्? सः महाशूरः अतुलपराक्रमशाली इत्येतत् सत्यं खलु? तदा अर्जुनः, इन्द्रप्रस्थे कुन्ती, पाण्डवाः, द्रौपदी च सुखिनः सन्ति, परन्तु यथा ते न जानीयुः तथा अर्जुनः सन्यासिवेषं धृत्वा द्वारकायां सुभद्रायाः पुरतः उपविष्टवान् अस्ति। अहमेव सः अर्जुनः। मयि भवत्याः यावान् अनुरागः अस्ति ततोपि द्विगुणितः अनुरागः भवत्यां मम अस्ति। एकस्मिन् शुभे दिने भवती परिणेतव्या। जीवनस्य सार्थक्यं सम्पादनीयं च इति मम सङ्कल्पः इति। तदा सुभद्रा लज्जिता अभवत्। सा शिरः अवनमय्य स्थितवती। अर्जुनः तां लतागृहं नीतवान्। तयोः परिस्थितिम् अवगत्य कृष्णः अर्जुनस्य सेवार्थं रुक्मिणीं नियोजितवान्। अर्जुनम् एव सदा ध्यायन्ती विरहतापतप्ता सुभद्रा अन्नाहारदिषुः अपि अनासक्ता जाता। देवकी देवी स्वपुत्र्याः अस्वास्थ्यं ज्ञातवती। भवती किमर्थं चिन्तयति? भवत्याः इच्छाम् आर्यपुत्रं वदिष्यामि, भवत्याः मनोभिलाषां पूरयिष्यामि इति सा वचनं दत्तवती। ततः देवकी एतं विचारं वासुदेवम् उक्तवती। सः एतं विषयम् उग्रसेनम् अक्रूरप्रभृतीं कांश्चन हितैषिणः च उक्तवान्। कृष्णस्य अनुमतिं स्वीकृत्य बलरामः यथा न जानीयात् तथा 10 दिनानन्तरं सुभद्रार्जुनयोः विवाहं निश्चितवान् वासुदेवः। ततः उद्योषणं कारितं यत् अन्तर्द्वीपे 10 दिनानि उत्सवः आचरणीयः इति। सः अन्तर्द्वीपः 10 योजनविशालः आसीत्। एतस्य उत्सवः निमित्तं द्वारकातः आबालगोपालाः बहवः द्वीपं प्रति प्रस्थिताः। स्वविवाहसन्दर्भे कृष्णः समीपे भवेत् इति आशयेन अर्जुनः सुभद्राम् उक्तवान्, भवती कृष्णं निवेदयतु।
यत् एतत् सन्दर्भे भवता अत्र अवश्यं स्थातव्यम् इति। एतदनुगुणं सा कृष्णम् उक्तवती। भ्रातः, भवान् अन्तर्द्वीपं यदि गमिष्यति तर्हि अत्र सन्न्यासिसेवायां लोपः भवेत् कदाचित्। अतः भवान् मा गच्छतु कृपया, अत्रैव भवतु इति। तदा कृष्णः, अस्मिन् समये भवत्या एव सन्न्यासिसेवा करणीया, न अन्येन केनापि इति उक्त्वा अन्तर्द्वीपं गतवान्।